Mud showed at Malpas, Krishna and Madhva Sarovara for washing. वन्दे वन्द्यं सदानन्दं वासुदेवं निरञ्जनम् इन्दिरापतिम् आद्यादि वरदेशवरप्रदम् वन्दे वन्द्यम् नमामि निखिलाधीश किरीटाघृष्टपीठवत् हृत्तमशमनेर्काभं श्रीपतेः पादपङ्कजं वन्दे वन्द्यम्. After one it is touched, it becomes 230 disciples, but easily lifted by who installs it on the pedestal and take up. जाम्बूनदाम्बराधारं नितम्बं चिन्त्यमीशितुः स्वर्णमञ्जीरसंगीतम् आरूढं जगदम्बया वन्दे वन्द्यम्. उदरं चिन्त्यमीशस्य तनुत्वेऽपि अखिलं भरं वलित्रयाङ्कितं नित्यम् उपगूढं श्रियैकया वन्दे वन्द्यम्. स्मरणीयं पुरो विष्णोः इन्दिरावासम् उत्तमैः अनन्तम् अन्तवदिवा भुजयोः अन्तरङ्गतं वन्दे वन्द्यम्. शङ्खचक्र गदा पद्मधराश्चिन्त्या हरेर्भुजाः पीनवृत्ता जगद्रक्षा केवलोद्योगिनो निशं वन्दे. Acharya Madhva also initiates 8 other ascetics for worship of Lord Krishna, who have founded the traditions of the 8 mathas. Among them, the redoubtable Vishnu Tirtha, brother of Purna Prajna for his extreme austerity and great learning, who is the only one to whom Acharya Madhva, the meanings of Omkara, is believed to be still alive and doing penance in Kumaradri Hill. Others Tirtha, Narahari Tirtha, Janardana Tirtha, Upendra Tirtha, Rama Tirtha and Adokshaja Tirtha. Initiated is Hrishikesha Tirtha. The system of 8 ascetics performing the ritual pujas by turn has continued to this day. The period of change of the matha performing the puja by rotation was increased to 2 years at the time of the famous saint Vadiraja. The period of change is called Paryaya and is a grand function lasting several days. वन्दिता शेषवन्द्योरुवृन्दारकं चन्दनाचर्चितोदारपीनांसकम् इन्दिरा चञ्चलापाङ्गनीराजितं मन्दरोद्धारिवृत्तोद्भुजा भोगिनं वीणयामो वासुदेवम्. देव
देवतामण्डलाखण्डमण्डनं प्रीणयामो वासुदेवम् सृष्टिसंहारलीलाविलासाततं पुष्टषाड्गुण्यसद्विग्रहोल्लासिनं दुष्टनिःशेषसंहारकर्मोद्यतं हृष्टपुष्टातिशिष्टप्रजासंश्रयं प्रीणयामो वासुदेवम् देवतामण्डलाखण्डमण्डनं प्रीणयामो वासुदेवम् प्रीणयामो वासुदेवम् प्रीणयामो वासुदेवम् A guide's voice